నారాయణీయం దశకం 67 స్ఫురత్పరానందరసాత్మకేన త్వయా సమాసాదిత భోగలీలాః అసీమమానందభరం ప్రపన్నాః మహాంతమాపుర్మదమంబుజాక్ష్యः నిలీయతే సౌమై మయ్యమాయం రమాపతిర్విశ్వమనోవిరామः इति स्म सर्वाः कलिताभिमानाः निरीक्ष्य गोविन्दतिरोहितो भूः राधाविदां तावदजातगर्वा मतिप्रियां गोपवधूं मुरारे भवानुपादाय गतो विदूरं तया सह स्वैरविहारकारी तिरोहिते तत्त्वयि जाततापाः समं समेताः कमलायताक्ष्यः वने वने त्वां परिमार्जयन्त्यो विषादमापुर्भगवन्नपारम् हा चूत हा चम्पककर्णिकार हा मल्लिके मालति बालवल्यः किं वीक्षितो नो हृदयैकचोरा इत्यादि तास्त्वप्रवाणविलेपुः इत्यादितास्त्वत्प्रवणाविलेपुः निरीक्षितोऽयं सखि पङ्कजाक्षः पुरो ममेत्याकुलमालपन्ति त्वां भावना चक्षुषी वीक्ष काचित् तापं सखीनां विगुणीचकार त्वदात्मिकात् कास्ता यमुना तटान्ते तवानुचक्रुः किल चेष्टितानि विजित्य भूयोऽपि तथैव मानात् त्वया विमुक्तां ददृशुच्चराधां ततः समन्ता विपिने समन्तात् तमोवतारावधिमार्गयन्त्यः पुनर्विमिश्रा यमुना तटान्ते वृषं विलेपुच्च जगुर्गुणांस्ते तथा व्यथा संकुलमानसानां व्रजाङ्गनानां करुणैकसिन्धो जगत्त्रयी मोहनमोहनात्मा त्वं प्रादुरासीरयि मन्दहासी सन्दिग्धसन्दर्शनमात्मकान्तं त्वां वीक्ष्य तन्व्यः सहना तदानीं किं किं न चक्रुः सम्प्रमदातिभारात् स त्वं गदात् पालय मारुतेसा नारायण अखिल गुरो भगवन् नमस्ते सर्वं श्रीकृष्णार्पणमस्तु।